हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतमस्ति। वयं तत्र श्री अरविन्दस्य श्रीमातुः विषये कथनविषये इत्युक्ते दी मदर् इति तस्य आङ्ग्लपुस्तकस्य संस्कृतेन परिशीलनं कुर्वन्तः स्मः। तत्र धनस्य विषये अवगमनं कथं भवेत्, आचरणं कथं भवेत् इति जानन्तः स्मः। अग्रे तस्मिन्नेव विषये काचित् इतोपि किञ्चित् ज्ञातव्यः विषयः अस्ति। सर्वमपि धनं भगवतः एव, ये तस्य धारकाः ते न्यासिनः न तु स्वामिनः, ट्रस्टीस् इति, नाट् पोसेसर्स्। अद्य इदं तेषां हस्ते वर्तते, सः अन्यत्र भवितुं शक्नोति धनं। यावत् अयं न्यासः तेषां पार्श्वे अस्ति तावत् तस्य निभालनं इत्युक्ते सम्भालनं ते कया रीत्या केन भावेन च कुर्वन्ति, कया चेतनया कस्मै प्रयोजनाय च तस्य उपयोगं कुर्वन्ति, इदमेव अवलम्बते सर्वम्। तदेव न्यासः इति ततः एव वदति। तत् कथं कुर्वन्तः स्मः, किमर्थं कुर्वन्तः स्मः इति एव ज्ञातव्यमस्ति। यत्किमपि युष्माकं सकाशे अस्ति, भवतां समीपे अस्ति, यत्किमपि युष्माभिः प्राप्तं सङ्गृहीतं वा तत्सर्वं श्रीमातुः एव इति अयं भावः धनस्य व्यक्तिगत व्यवहार समये स्यात् भवताम्। तत्र विचारः कथं भवेत् इत्युक्ते तत्सर्वं श्रीमातुः एव इति एव भावना अस्माकं भवेत्। अस्माकं समीपे वयं सम्पादितवन्तः, अस्माकं समीपे अस्ति वा, अस्माकं समीपे धनम् आगतं वा, किमपि भवतु, तत्र तस्याः एव इति व्यक्तिगतव्यवहारसमये एवं स्यात् अस्माकं विचारः। मा क्रियताम् अभियाचना, अपितु यत्किमपि तस्याः सकाशात् प्राप्नुथ तत् स्वीक्रियताम् उपयुज्यताम् च। तेषु एव कार्येषु यदर्थं तत् युष्मभ्यं प्रदत्तम्, यन्निमित्तं तत् धनं तत्र भवते अथवा भवद्भ्यः वा दत्तं तत् तन्निमित्तमेव उपयोक्तव्यम्। एतत् सर्वदा मनसि भवेत्। तत्र किमपि विशेषरूपेण किमपि डिमाण्ड् सदृशमपि किमपि न करोतु। यत् ददाति तत् यस्मिन् निमित्तं दत्तवती तन्निमित्तमेव तस्य उपयोगः भवतु। भवता सर्वदा निस्वार्थाः नितान्त न्यायनिष्ठाः यथा तत्र यथा यत् अधिकारिणः यथाकारिणः सूक्ष्मांशेषु सावहिताः श्रेष्ठन्यासिनः। इत्युक्ते न्यासविषयेपि कथं चिन्तनं, नितान्तं न्यासनिष्ठा भवेत् इति। सूक्ष्मांशेषु अपि विशेषरूपेण अस्माकं अवधानं भवेत् इति अत्र स्पष्टं। ते एव श्रेष्ठन्यासिनः भवन्ति, इत्युक्ते ते एव पर्फेक्ट् ट्रस्टीस् भवन्ति। अवधेयम् इदं सदैव यत् यूयं तस्याः एव सम्पत्तिं व्यवहरथ न तु स्वकीयम्। एतत् मनसि भवेत्। किमिति, तस्याः एव धनम् अहं किमपि तत्र कार्यनिमित्तम् उपयोगं कुर्वन् अस्मि इति एव भावना सर्वदा भवेत्। एतत् अवधेयम्। अपरतः यत्किमपि तस्याः अर्धे प्राप्नुथ तत् तस्याः समक्षं भक्तिपूर्वकं निवेदयेत।
तस्मात् एव सा किमपि दैवकार्यनिमित्तं किमपि धनं वयं प्राप्तवन्तः अत्यन्त अत्यन्त अतीव श्रद्धया तन्निमित्तमेव तस्य उपयोगः भवेत् भक्तिपूर्वकम् इति वदन्ति। तन्मध्यात् किमपि स्वस्य अन्यस्य वा अर्थे मा व्यवहरत। तत्र अन्य निमित्तं तत् धनम् इति न चिन्तनीयमेव। धनस्य अर्थे धनिकानां समक्षं मस्तकं मा अवनमयत। धनिकानां समीपे तत्र किमपि तत् शिरः तत्र किमपि नमनं कृत्वा याचनम् इत्यादिकं न करोतु। न अपि तेषाम् आडम्बरेण धनबलेन प्रभावेण वा अभिभूतः भवता आकृष्टः न भवतु। तस्मिन् मायाजाले न पततु। धनिकान् दृष्ट्वा तेषां व्यवहारेण तस्य आडम्बरेण आकृष्टाः न भवतु। तस्मिन् मोहे न पततु। यदा यूयं श्रीमातुः अर्थे किमपि याचथ तदा एतत् अनुभवनीयं यत् सा एव स्वकीय संपदः स्वल्पभागं युष्मद्वारा अभ्यर्थयति। एतत् उत्तममस्ति। यदा वयं श्रीमातुः अर्थे किमपि याचथ तत्र श्रीमातुः निमित्तं कमपि कस्य समीपमपि गत्वा याचनां कुर्मः चेदपि किं चिन्तनीयम् इत्युक्ते अस्माकं सा एव स्वकीय सम्पदः तस्याः समीपे यद् धनमस्ति या सम्पत् अस्ति तत्र तस्मात् एव सा एव किञ्चित् ददति अस्ति। पुनः तस्याः निमित्तमेव उपयोगं कर्तुं तस्याः धनमेव सा ददति अस्ति इति अस्माभिः अवश्यम् अवगन्तव्यम्। स्वल्पभागं भवद्वारा अभ्यर्थयति। अपि च यः एवं याच्यते सः स्वप्रत्युत्तरेण परीक्षिष्यते। तथा यदि याचनां यदि कुर्मः तर्हि तस्य प्रत्युत्तरं वयं परिशीलनं कर्तुं शक्नुमः। यं कमपि तत्र श्रीमातुः निमित्तमेव दैवकार्यनिमित्तमेव धनं यदि पृच्छन्तः स्म तर्हि तत्र तस्याः सम्पत्तेव अस्ति तत्रापि ततः सा एव स्वल्पं ददत् अस्ति। पुनः तस्याः निमित्तमेव वयम् उपयोगं कुर्मः इति एव चिन्तनं भवेत्। किन्तु यः तत्र ददाति यः दातुं सिद्धः अस्ति तस्य प्रतिस्पन्दनात् तत्र अस्माभिः किञ्चित् तत् परिशीलनीय भवति। प्रतिस्पन्दनं यदि परिशीलनीयं भवति अत्यन्त सूक्ष्मः विषयः। अतः विशेषतया वयम् एतं विषयं यदा ज्ञातवन्तः तदा धनस्य विषये प्रप्रथमं चिन्तनीयं विशिष्टा सा काचित् शक्तिः इति। एकमेकं रूप्यकम् एकमेकं लक्षम् एकमेकं सहस्रम् एकमेकं कोटि किमपि समीपम् आगच्छतु तस्य व्ययसमये अत्यन्त जागरूकाः भवामः। अस्माकं दृष्टिः तस्याः एव देव्याः एव सम्पत् सा एव दत्तवती पुनः तस्य एव ददतस्मि इति एव अस्माकं विचारः सर्वदा सर्वथा भवेत्। न स्वस्य न परस्य इति अत्र स्पष्टं श्री अरविन्दः सूचयति। कृपया सर्वमपि वयम् अवगच्छामः आचरामः। जयतु जयतु संस्कृतं जयतु जयतु भारतम्।